सुप्रभातं. Can you hear me? श्रूयते वा? अस्तु, आरम्भं कुर्मः. अद्य किम् अभ्यासवर्गः भविष्यति. गुरुरेव गतिर्गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे, न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो. ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा, कुर्वे सेवाञ्च कायेन, वन्दे संस्कृतमातरम्. यो नरः संस्कृतव्योम्नि, ह्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः. आदौ सुभाषितानाम् अभ्यासं कुर्मः. ततः परम् अभ्यासार्थं एक्सरसाइज विल डू द एक्सरसाइज. कृष्णमूर्ति महोदय सुभाषितं पाठयामि, अनुवदतु. ओके. व्याघ्रीव तिष्ठति, व्याघ्रीव तिष्ठति. द्विवारं. ओह सॉरी. व्याघ्रीव तिष्ठति. जरा परितर्जयन्ति, जरा परितर्जयन्ति. जरा परितर्जयन्ति. रोगाश्च शत्रव इव, रोगाश्च शत्रव इव. रोगाश्च शत्रव इव. प्रहरन्ति देहम्, प्रहरन्ति देहं. प्रहरन्ति देहं. आयुः परिस्रवति, आयुः परिस्रवति. आयुः परिस्रवति. भिन्नघटाभिवाम्भः, भिन्नघटादिवाम्भः. भिन्नघटादिवाम्भः. लोकस्तथापि, लोकस्तथापि. लोकस्तथापि. अहितमाचरतीति चित्रम्, अहितमाचरतीति चित्रम्. अहितमाचरतीति चित्रम्. सम्यक्. इदानीं सम्पूर्णां पङ्क्तिं पाठयामि, एकवारम् अनुवदतु. व्याघ्रीव तिष्ठति जरा परितर्जयन्ति, व्याघ्रीव तिष्ठति जरा परितर्जयन्ति. रोगाश्च शत्रव इव प्रहरन्ति देहम्, रोगाश्च शत्रव इव प्रहरन्ति देहम्. आयुः परिस्रवति भिन्नघटादिवाम्भः, आयुः परिस्रवति भिन्नघटादिवाम्भः. लोकस्तथाप्यहितमाचरतीति चित्रम्, लोकस्तथाप्यहितमाचरतीति चित्रम्. सम्यक् महोदय, धन्यवादः. धन्यवादः भगिनी. अग्रे विष्णुप्रिया रवि भगिनी. विष्णुप्रिया भगिनी, कैन यू हियर मी? नमस्ते. नमस्ते. You hear me? यस. त्यागो गुणो वित्तवताम्, त्यागो गुणो वित्तवताम्. त्यागो गुणो वित्तवताम्. वित्तं त्यागवतां गुणः, वित्तं त्यागवतां गुणः. वित्तं त्यागवतां गुणः. परस्परवियुक्तौ तु, परस्परवियुक्तौ तु. परस्परवियुक्तौ तु. वित्तत्यागौ विडम्बना. वित्तत्यागौ विडम्बना. वित्तत्यागौ विडम्बना. सम्यक् भगिनी, धन्यवादः. धन्यवादः. सुमा भगिनी, सुमाडी, श्रूयते वा? या शृणु. न सा सभा, न सा सभा
द्विवारं न सा सभा यत्र न सन्ति वृद्धाः यत्र न सन्ति वृद्धाः यत्र न सन्ति वृद्धाः वृद्धा न ते वृद्धाः न ते वृद्धाः न ते येन वदन्ति धर्मम् येन वदन्ति धर्मम् येन वदन्ति धर्मम् धर्मो न वै यत्र धर्मो न वै यत्र धर्मो न वै यत्र च नास्ति सत्यम् च नास्ति सत्यम् च नास्ति सत्यम् सत्यं न तद्यत् सत्यं न तद्यत् सत्यं न तद्यत् छलनानुविद्धम् चलनानुविद्धम् चलनानुविद्धम् इदानीं सम्पूर्णां पङ्क्तिं पाठयामि एकवारम् अनुवदतु न सा सभा यत्र न सन्ति वृद्धाः न सा सभा यत्र न सन्ति वृद्धाः वृद्धा न ते ये न वदन्ति धर्मम् वृद्धाः न ते ये न वदन्ति धर्मम् धर्मो न वै यत्र च नास्ति सत्यम् धर्मो न वै यत्र न धर्मो न वै यत्र च नास्ति सत्यम् सत्यं न तद्यच्छलनानुविद्धम् सत्यं न तद्यच्चलनानुविद्धम् सम्यक् धन्यवादः धन्यवादः अग्रे फणिराज महोदय हरि ओम महोदय। नमो नमः नमो नमः। गुणायन्ते दोषाः गुणायन्ते दोषाः द्विवारं गुणायन्ते दोषाः सुजनवदने दुर्जनमुखे सुजनवदने दुर्जनमुखे सुजनवदने दुर्जनमुखे गुणादोषायन्ते गुणा दोषायन्ते तदिदं गुणा क्षम्यतां हा वदतु गुणादोषायन्ते गुणा दोषायन्ते तदिदमपि नो विस्मयपदम् तदिदमपि नो विस्मयपदम् द्विवारं तदिदमपि नो विस्मयपदम् महामेघः क्षारम् महामेघः क्षारम् महामेघः क्षारम् पिबति कुरुते वारिमधुरम् पिबति कुरुते वारिमधुरम् पिबति कुरुते वारिमधुरम् फणीक्षीरं पीत्वा हणि क्षीरं पीत्वा हणि क्षीरं पीत्वा वमति गरलं दुस्सहतरम् वमति गरलं दुस्सहतरम् वमति गरलं दुस्सहतरम् इदानीं सम्पूर्णां पङ्क्तिं पाठयामि एकवारम् अनुवदतु अस्तु। गुणायन्ते दोषाः सुजनवदने दुर्जनमुखे गुणायन्ते दोषाः सुजनवदने दुर्जनमुखे गुणादोषायन्ते तदिदमपि नो विस्मयपदम् गुणादोषायन्ते तदिदमपि नो विस्मयपदम् महामेघः क्षारं पिबति कुरुते वारिमधुरम् महामेघः क्षारं पिबति कुरुते वारि मधुरम्
फणी क्षीरं पीत्वा वमति गरलं दुस्सहतरम् फणी क्षीरं पीत्वा वमति तरलं दुस्सहतरम्। अस्तु, धन्यवादः महोदय। धन्यवादः। अग्रे श्रीनिवास महोदय। नमस्ते। नमस्ते। वनेऽपि सिंहा वनेऽपि सिंहा वनेऽपि सिंहा मृगमांसभक्षिणो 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 बुभुक्षितानैव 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 तृणं चरन्ति तृणं चरन्ति तृणं चरन्ति एवं कुलीना एवं कुलीना व्यसनाभिभूताः व्यसनाभिभूता न नीचकर्माणि न नीचकर्माणि समाचरन्ति। समाचरन्ति। पुनः एकवारं सम्पूर्णां पङ्क्तिं पाठयामि। वनेऽपि सिंहा मृगमांसभक्षिणो वनेऽपि सिंहा मृगमांसभक्षिणो बुभुक्षितानैव तृणं चरन्ति बुभुक्षितानैव तृणं चरन्ति एवं कुलीना व्यसनाभिभूता एवं कुलीना व्यसनाभिभूता न नीचकर्माणि समाचरन्ति। न नीचकर्माणि समाचरन्ति। अस्तु धन्यवादः। महोदय। आदौ किञ्चित् नूतनं विषयं पठामः, अनन्तरम् अभ्यासार्थं गच्छामः। तत्र पदसङ्ग्रहः इति कश्चन भागः अस्ति, यत्र क्रियापदानां वा इत्यादीनां एवं रूपाणि दत्तानि, तानि एकवारं पश्यामः। तत्र आदौ पठ्धातोः पश्यामः, अनन्तरम् एवमेव भवन्तः अन्येषां धातूनामपि रूपाणि द्रष्टुं शक्नुवन्ति। अत्र एवं रूपाणि सन्ति। तत्र आदौ एकक्षणं प्रथमभागं पश्यन्ति चेत् एतद्वयं किं तिङ् प्रत्ययाः इति, सुप् तिक् तिङ् इति प्रत्ययद्वयं वयं जानीमः। तत्र तिङ् प्रत्यये अन्तर्गतानि एतानि रूपाणि, यथा तत्र पठति, पठिष्यति इत्यादि लकारान् वयं जानीमः। तत्र तिङ् प्रत्ययः अत्र सर्वत्र अस्ति इति सूचितम्। अत्र इतः द्वितीय विभागतः एतावत् पर्यन्तं कृदन्तरूपाणि इति वक्तुं शक्नुमः। तत्र तिङ् प्रत्ययम् आदौ पश्यामः। सो पठति इति यदस्ति वर्तमानकालः, पठ्यते इति कर्मणि, पठिष्यति इति लृट्। यद्यपि तत्र दशलकाराः सन्ति, तथापि अत्र एतावताम् अभ्यासः भवतु इति आदौ दत्तमस्ति। सो वर्तमानकालः कर्मणि प्रयोगे भवति, पुनः पठिष्यति इति भविष्यत्कालः। एतत् त्रिषु लिङ्गेषु अपि समानं भवति। इदानीं पठति इति अस्ति चेत् सः पठति, सा पठति इति। त्रिषु लिङ्गेषु इत्युक्ते तत्र प्रथम पुरुषे तत् पठति मित्रं, तत् मित्रं पठति, एवं पठ्यते इत्यपि समानं, पठिष्यति इत्यत्रापि समानं। पुनः अत्र द्वितीयं भवति। अत्र तव्यत् अनियर् इति प्रत्ययौ भवतः। यदा तव्यत् प्रत्ययः भवति तदा पठितव्यम् इति रूपं भवति। अनियर् प्रत्ययः यदा भवति पठनीयम् इति रूपं भवति। अत्रापि किं
लिङ्गाधारेणापि परिवर्तनं भवति। पाठः पठितव्यः, पाठः पठनीयः, पठितव्या, पठनीया इति एवं लिङ्गभेदः अपि अस्ति। तृतीयम् अस्ति त-प्रत्ययः। त-प्रत्ययः अत्र अपि लिङ्गभेदः अस्ति। पठितः, पठिता, पठितं पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे भवति। अत्र पठितः तेन पाठः पठितः, तया कथा पठिता, तेन किं पठितं, तेन काव्यं पठितम् इति एवं लिङ्गभेदः भवति। अत्र पुनः अग्रिमं भवति तवतु प्रत्ययः। तत्र सामान्यतया वयं भूतकालप्रयोगे प्राथमिकस्तरे तवतु प्रत्ययमेव उपयुज्य वाक्यानि रचयामः। पठितवान्, पठितवती, गतवान्, गतवती इत्यादि। तत्र यदि लकारेषु वयं लङ् लकारम् अभ्यासं कुर्मः, अपठत् इत्यादि। पठितवान्, पठितवती, पठितवत् इति एवम् अत्रापि लिङ्गभेदः अस्ति। अग्रे पठन्, पठन्ति इति। अत्र शत्रुप्रत्ययः इति कश्चन प्रत्ययः अस्ति। तत्र पठन्, लिखन्, इदानीं तत्र प्रेजेंट कंटिन्यूअस इति यदुच्यते तत्र अस्य प्रयोगः भवति। पुनः पठित्वा, प्रपठ्य, पठितुम् इति। अत्र सर्वत्र यदि अव्ययानां योजनं भवति चेत् तत्र रूपभेदः भवति। अत्र यदि पठ् धातोः कृते त्वा प्रत्ययं योजयामः तर्हि पठित्वा इति भवति। यदि पठ् धातोः कृते एव उपसर्गः पूर्वं भवति तदानीं त्वा प्रत्ययः न भवति, किन्तु ल्यप् इति उच्यते। प्रपठ्य, अत्र प्र इति उपसर्गः। अग्रे पठितुम्, अत्र तुमुन् प्रत्ययः अस्ति। एवं केषाम् इदानीं तव्यत्, अनियर्, त प्रत्ययानां प्रयोगः कदा भवति? यदा कर्मणि प्रयोगं वयं कुर्मः। तत्र आङ्ग्लभाषायाम् एक्टिव् वाय्स्, पैसिव् वाय्स् इति जानन्ति। तत्र कर्मणि प्रयोगे तव्यत्, अनियर्, त प्रत्ययानाम् उपयोगः भवति। कर्तरि प्रयोगे तवतु शत्रुप्रत्ययानाम् उपयोगं कुर्मः। सद्यः एतावान् भागः भवतु। अग्रिमे वयं कथं तेषां वाक्यरचना कथम् इत्यादि पठिष्यामः। तत्र पुस्तके एवं प्रत्येकं पाठे अपि बहूनि एतादृशरूपाणि सन्ति। प्रत्येकं धातुम् आधृत्य तत्र रूपाणि दत्तानि, तत् पश्यन्तु। तेन आधारेण कदाचित् वाक्यरचना अपि करणीया भवति। अद्य अभ्यासवर्गः भविष्यति इति पूर्वं मया सूचितं। तत्र विशेष्यविशेषणभावम् आधृत्य पुनः सन्धिं वयं पठितवन्तः। द्वयस्य आधारेण अद्य भविष्यति। तत्र सर्वेषाम् अवकाशः भवतु। प्रश्नम् एकवारं सम्यक् पश्यन्तु। विशेषविशेषणानि पृथक् कुरुत। अत्र विशेषणानि विशेष्याणि मिलित्वा सन्ति, तेषां पृथक् पृथक् करणीयम्। अहं यं पृच्छामि सः एव उत्तरं वदेत्। आदौ विशेष्यमेव। छाया भगिनी, छाया वैद्य। नीलः is विशेष्यं आदौ। विशेषण विशेष्य। अच्छा। वृक्षः, रामः, छात्रः, गृहिणी, बालिका, लेखनी, फलम, द्वारम,
गृहं विद्यालयः सम्यक् भगिनि। अग्रे विशेषणानि वदतु। विशेषणानि नीलः उन्नतः बुद्धिमान् उत्तमा चतुरा सुंदरी मलिनं फलं श्वेतं विशालं दश। सम्यक्, उत्तमं, सम्यक् उक्तं भगिनि। एवम् अस्माभिः विशेषविशेषणानि कानि इति ज्ञातव्यानि। अग्रे अत्र सुन्दर इति पदम् उपयुज्य वाक्यानि पूरणीयानि। उदाहरणम् अत्र एकं दर्शितं, लेखनी इति अस्ति, सुन्दरी लेखनी इति भवति। एवं वचनानुसारं किं रूपं भवेत् इति ज्ञात्वा वक्तव्यं। प्रदीप राज महोदय। नमस्ते भगिनी। नमस्ते। सुंदरी लेखनी सुन्दराः बालिकाः। गौरी शब्दवत् सुन्दरी इत्यस्य बहुवचनरूपं। सुन्दरी बालिकाः। सुन्दर्यः बालिकाः। सुन्दर्यः बालिकाः। सौन्दर्यसु I don't know madam. सुन्दरीषु कथासु। सुन्दरीषु कथासु। सुन्दर्ये पुष्पे। पुष्पम् इति नपुंसकलिङ्गः, अतः सुन्दरम् इति भवति। पुष्पं पुष्पे पुष्पाणि। सुन्दरं पुष्पे। सुन्दरं सुन्दरे सुन्दराणि। तर्हि द्विवचनं किं भवति? पुष्पे। उत्तमं, सुन्दरे पुष्पे। सुन्दरे पुष्पे। सुन्दरः छात्रः। उत्तमं। सुन्दरं पुस्तकम्। उत्तमं। सुन्दराः पाठाः। सुन्दरं वस्त्राभ्याम्। वस्त्राभ्याम् इति द्विवचनमस्ति, तर्हि सुन्दरौ वस्त्राभ्याम्। सुन्दराभ्यां वस्त्राभ्याम्। सुन्दराभ्यां वस्त्राभ्याम्। सुन्दर्यौ नार्यौ। सुन्दरेभ्यां तरुणेभ्यः। तरुणेभ्यः इति अस्ति, तर्हि सुन्दरेभ्यः तरुणेभ्यः। उत्तमम्, उत्तमप्रयत्नः महोदय। थैंक यू। एवम् अन्येषामपि उत्तमः वा इति भवतु, गुणवान् इत्यस्य तत्र शब्दं पठित्वा अनन्तरं तादृशप्रयोगं कुर्मः। सुन्दरः, उत्तमः, विनयशीलः, एतादृशानि विशेषणानि उपयुज्य अपि वयं किम् अभ्यासं कर्तुं शक्नुमः। अग्रे अत्र किम् आवरणे कोष्टके in the bracket 2 words are given. तत्र किं कथं भवतु अथवा कथं न भवतु इति आधारेण वाक्यानि रचनीयानि। स्वर्णा भगिनी। नमस्ते भगिनी। नमस्ते। बालकः अध्ययनशीलः भवतु, निद्राशीलः न भवतु। उत्तमम्। चिन्तनम् उत्तमं भवतु, अधमं न भवतु। वाक्यानि सरलानि भवन्तु,
कठिनानि न भवन्तु चिन्तनं निर्मलं भवतु अत्र जलमिति भवितव्यमासीत् चिन्तनं जलमिति निर्मल चिन्तनं निर्मलं भवतु एकक्षणं भगिनि हा अधुना पठतु जलं निर्मलं भवतु मलिनं न भवतु वाक्यानि छात्रः इति भवतु छात्राः एकक्षणं छात्राः उत्तीर्णाः भवन्तु अनुत्तीर्णाः न भवन्तु सम्यक् भगिनि धन्यवादः धन्यवादः अग्रिमम् अस्ति किं विभक्त्याधारेण तत्र विभक्तिः का अस्ति इति ज्ञात्वा उत्तरं वक्तव्यं वेङ्कटरमणशर्मा महोदय गुरुभ्यो नमः नमस्ते नमस्ते गायिका उदाहरणवाक्यं मास्तु अग्रे ओके धन्यवादः रमेशक परीक्षाणां अधिक अङ्कानां प्राप्नोति अत्र अधिक इति अस्ति अङ्कान् इति विशेष्यम् अस्ति तर्हि अधिक इत्यस्य किं भवति अधिक विशेष्यं विशेषणम् अस्ति विशेषणं वा किम् अङ्कान् इति द्वितीया बहुवचनम् अधिकान् अधिकशब्दस्य अधिकान् सम्यक् अग्रे द्वितीयवाक्यं बालकाभ्यां सह अहं गच्छामि द्वि इति शब्दस्य द्विवचनं द्वितेन इल्ल न भवतु महोदय द्वाभ्यां धन्यवादः द्वाभ्यां बालकाभ्यां सह अहं गच्छामि गुरुः छात्रान् पाठयति सुशीलेन छात्रान् इति अस्ति छात्रान् सुशीलान् उत्तमं सुशीलान् पाठयति गुरुः सुशीलान् छात्रान् पाठयति उत्तमं धन्यवादः महोदय धन्यवादः रम्या भगिनी कैन यू हियर मी रम्या आर श्रीलता भगिनी माता खिन्नाभ्यां पुत्राभ्यां फलं दत्वा समाधानं करोति Ma'am, can I know the meaning of khinna? Sad. Okay. Eka lata vriksham alambya vardhate. Kriddhe mahile vadam kurutaha. Aham sthulaihi aksharaihi patram likhami. Cheturaha balakaha विशालाभ्यां नयनाभ्यां वीक्षन्ते उत्तमं भगिनी धन्यवादः अमृता राम भगिनी नमस्ते नमस्ते
नगरे शशनानि भवानानि निमित्तानि। तत्र षट् इति ओ, षट्। संख्या ओ, सर्व ओके, ओके। तर्हि किं भवति? षोडश नगरे न नगरे न षट् भवनानि षट् निर्मितानि। सॉरी, नगरे षट् भवनानि निर्मितानि। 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 सम्यक्। अग्रे सस्यश्यामला भारतमातरं वन्दे। भारतमातरम् इति द्वितीया एकवचनं। तर्हि सस्य श्यामला भारतमातरं वन्दे। त्रिषु स्त्रीषु राधा सुन्दरम् अस्ति। राधा स्त्रीलिङ्गः। स्त्रीलिङ्ग सॉरी, सुन्दराशु अस्ति। सुन्दरी अस्ति। सर्वेषु जनेषु देवः अस्ति। सम्यक्। सर्वेषु जनेषु देवः अस्ति। धन्यवादः भगिनी। धन्यवादः। एवं किं संख्यावाचकशब्दानपि पठितवन्तः। अतः तादृश अभ्यासाः अपि अस्माभिः कर्तव्याः। इदानीं सन्धि, एतावत्पर्यन्तं वयं विशेष्यविशेषणमाधृत्य तत्र अभ्यासान् दृष्टवन्तः। अत्र सन्धिः, आदौ किं समस्तपदं दीयते, अनन्तरं सन्धिं विभज्य सन्धि नाम किम् इति वक्तव्यम्। ऊर्मिळा भगिनी, नमस्ते। नागेन्द्रः, नाग प्लस इन्द्रः गुणसन्धि। सम्यक्। वाणीशा इस् वाणी प्लस ईशः सवर्ण दीर्घसन्धि। वसन्तर्तु इस् वसन्तः प्लस ऋतुः गुणसन्धि। Next one is bhavatotsaha is bhavatu plus utsaha. Bhavatu plus utsaha is savarna dirgha sandhi. Uttamottamam is uttama plus uttamam guna sandhi. Pratyivacha is prati plus uvacha yan sandhi. उत्तमं भगिनी। तत्र यदा विभागं कुर्मः वयं तदानीं उदाहरणार्थं तत्र वसन्तर्तुः इत्यत्र वसन्तः ऋतुः इति विभागः मास्तु, वसन्त ऋतुः इति भवतु। धन्यवादः। प्रवीणा राव भगिनी। गृहोपस्थितिः, गृह प्लस उपस्थितिः। सन्धिः कृत्वापि, कृत् वो प्लस वापि। पक्वौदनम, पक्व प्लस औदनम, ओदनम। यदैव, यद प्लस इव, एव। राजऋषिः, राजः प्लस ऋषिः। तस्य इदं, तस्य प्लस आइदम, सॉरी, तस्य प्लस इदम। अयादि इति किञ्चित् पठितवन्तः खलु? ओके। तस्य प्लस अयाइदम। अयादि मध्ये किं भवति?
ऐ ओ औ पूर्ववर्णे, तर्हि किं भवति? तस्यै इदम्। तस्यै इदम्। ओके, अस्तु, धन्यवादः भगिनी। धन्यवादः। अत्र यदि अवलोकयन्ति चेत् कृत्वा इति त्वा प्रत्ययः अस्ति, कृ धातोः त्वा प्रत्ययः अस्ति। अतः यदा विभागं कुर्मः कृत्वा, अतः पदसङ्ग्रहः इति यः भागः अस्ति सः अपि ज्ञातव्यः। पक्वा ओदनम्. So if you remember what is the guna, adeshas of guna or adeshas of vriddhi, then you can easily identify which sandhi it is and you can split the words. So raja rishihi ityatra prakritibhavah, atra रूपं प्रकृतिभावः यथा भवति तथा दत्तमस्ति, अतः प्रकृतिभावः अत्र। तस्यै इदम् अयादिसन्धिः, यदा ऐ पूर्ववर्णे भवति तदानीम् अयु इति आदेशः भवति ऐकारस्य, तदानीं तस्या इदम् इति रूपं भवति। अग्रे पश्यामः। KVS अय्यर महोदय। गुरुवत्र। गुरु प्लस अत्र गुणसन्धि। गुरु प्लस अत्र गुरु गुणसन्धि। तत्र कृष्णोतिथिः। कृष्णोतिथिः, कृष्ण प्लस अतिथि पूर्वरूपसन्धि। सम्यक्। मन्वन्तरं, मनु अन्तरं, मन्वन्तर यान्दावान्दादसन्धि न, गुरुवत्र इत्यत्र यथा भवति तथैव मनु अन्तरं। मनु अन्तरं यण्सन्धि। सम्यक्। उदाहरणे अस्मिन्, उदाहरणम् उदाहरण अस्मिन् पूर्वरूपसन्धि। वरे पूर्वरूपसन्धि। अरे बाल आगतौ, बाल आगतौ अयादिसन्धि। तत्र in prakrtibhava we have learnt one more thing. prakrtibhava, correct. Okay. नद्यत्र, नदी अत्र, नदी यण्सन्धि। सम्यक्, धन्यवादाः। एवम् अग्रे पश्यामः। अत्र इदानीं द्वितीय सन्धि विभागे द्वितीय अभ्यासः। विभज्य दत्तमस्ति, तस्य सन्धिं कृत्वा सन्धिनाम वक्तव्यम्। अमिता भार्गव भगिनी। प्रयत्न कुरु। किञ्चित् सन्देहः अस्ति अस्मि। दिस् थिङ्ग् वन्दे, वन्दे उत्तमपुरुष प्रथमवचन, वन्दते सा देवां वन्दते, वन्देते। सा देवं वन्दते। वन्दते न? अहं देवं वन्दे। सुधा योग अर्णवः, सुधार्णवः, सवर्णदीर्घः सन्धि। आम्, सम्यक्। श्रुत योग ऋषिः, श्रुतर्षिः गुणसन्धि। श्रुतर्षिः इति आचरन्ति,
इत्यार्चरन्ति यन् सन्धि उत्तमम् श्रुते योग एतस्मिन् श्रुतैतस्मिन् श्रुते एकारस्य स्थाने अय आदेशः सो ऐ आदेशः वृद्धि सन्धि नो ए और ऐ ए एन आई सवर्ण दीर्घ नो सवर्ण अयादि अयादि एतये तस्मिन् यादि ए और ऐ so in the same ekara swara same a and I तत्र स्वरः एव भवेत् इति उक्तं खलु पुनः परिवर्तनं सूचितं खलु लास्ट इन द लास्ट क्लास सामान्य स्वर अस्ति आम् सामान्य अयादि सन्धि सामान्य स्वर so in ayadi sandhi purvavarna a I o au should be there and in paravarna any swara not particular same swara any also swara. can be there Same swara also can be done. Yes, thank you this vrikshau आरोपितौ वृक्षावरोपितौ अयादि सन्धि सम्यक् वर्षा योग ऋतुः एक वर्षा प्लस ऋतुः आ प्लस अर will be yan sandhi a plus ri will be guna sandhi or yeah guna sandhi also happens here but here so if you observe here shrutarshihi so so in guna sandhi ar will be adesha but in when prakriti bhava happens so here both options are there you can choose anyone varsha rituhu it is prakriti bhava धन्यवाद shall I try this okay this is the same अग्रे अन्येषामपि अवकाशः भवति धन्यवादः विष्णुप्रिया भगिनी नमस्ते नमस्ते तौ प्लस एकदा औ प्लस ए yeah I didn't attend that class au when au is in purvavarna and any swara in paravarna which sandhi happens there au plus a ayadi right yeah okay so then I didn't attend that class so okay tavekada ayadi sandhi okay. Next भानु प्लस उदयः सवर्ण दीर्घ संधि भानोदयः sorry महा प्लस औ सुख्यम I think that follows the same ayadi sandhi not ayadi vriddhi sandhi mahotsukyam vriddhi sandhi pita iti a plus e that's guna sandhi piteti sadhu plus idam u plus e
साधु that I don't know. Sadhu plus idam. यण् सन्धि Yan sandhi. Okay. साध्विदम् Sadvidam. Nile plus ambare, a plus a, so nilembare. That is gunasandhi. No, here another Nile ambare. Nilembare. Yan sandhi is it? Purva Rupa sandhi. Okay. Yeah, the first three sandhis I know, the rest of them I don't know yet. Okay, you practice Bhagini. Sure. Then next you can identify them. Yeah. धन्यवादाः. अद्य किम् अभ्यासः इति केऽपि हस्तं न उत्तोलयन्तः सन्ति? अस्तु, स्वर्णा भगिनी. भीतिः मास्तु. यदि वयं दोषम् अथवा एवं वदामः तदानीमेव एवं किं धैर्यं प्राप्नुमः, वक्तुं शक्नुमः. अस्तु. पठन्त्ये प्लस एतैः ए प्लस पठन्त्येतैः अयादिसन्धि. तत्र अ प्लस ये, तत्र प्लस एकदा, अ प्लस ये ऐ, तत्रैकदा वृद्धि संधि. गिरि प्लस ईशः गिरीशः सवर्ण दीर्घ संधि. पितृ प्लस अंशः ऋ प्लस पितृंशः पितृ प्लस अंशः उ प्लस पितृंशः सम्यक् सन्धिः. पितृ उ प्लस न जानामि. यण् सन्धिः. नै प्लस अकः नैकः नयेकः. अयादिसन्धौ कथं भवति? ऐ इति अस्ति. नायकः. सम्यक्. वेल्कम् एस् आदेश. नायकः. पुरुष प्लस उत्तम पुरुषोत्तम. पुरुष प्लस पुरुषोत्तम गुणसन्धि. रामो प्लस अहसत् ओ प्लस रामौसहत् रामोहसत् रामो अहसत्. रामो अहसत् इति. सम्यक् भगिनि. अग्रे रम्या भगिनी सिद्धा अस्ति वा? सो अत्र वाक्यानि सन्ति. वाक्येषु कथं तत्र अत्र तु मया हैलैट् कृतम् अस्ति, परन्तु परीक्षायाम् एवं न भवन्ति. रम्या भगिनी. रम्या आर् भगिनी. कैन यू हियर मी? यस्. अन्येषाम् अवकाशं ददामि. शङ्करश्री वेङ्कटपद्मजा भगिनी. नमो नमः महोदय. नमो नमः. राजर्षिः इति पदमस्ति खलु, यत् हैलैटेड् इन् रेड्, तस्य सन्धि छेदं कृत्वा कः सन्धिः? नमो नमः महोदय. Yes, I can hear you. श्रूयते वा? क्षम्यताम्, इंटरनेट् प्राब्लम् प्रायः.
जनकः राज प्लस ऋषिः जनकः राजर्षिः आसीत् जनकः राजऋषिः आसीत् सन्धिः गुणसन्धि पूर्वदिशि भानुदयः भवति भानु प्लस उदयः पूर्वदिशि भानु उदयः भवति Can you hear me, भगिनी? आं महोदय गिरि प्लस ईशः गिरीशः सवर्णदीर्घसन्धि इति वदामि सम्यक् एव किल मात्रा पच्यत ओदनः पच्यतः न पच्यत ओदनः एवमेव भवति एतत् प्रकृतिसन्धि क्षम्यतां महोदय प्रकृतिभाव पच्यते ओदनः अस्तु महोदय महोदय एकवारं प्रकृतिभावः पुनर् I did not get it right. What is the rule for it? So in Prakriti Bhava, actually it is not, we don't call it as Sandhi. When Sandhi does not take place there, then Prakriti Bhava happens. For example, Raja Rishihi, we have seen the example there. Raja, however, we can do Rajarshihi, Gunasandhi. But when Gunasandhi does not takes place there, then Prakriti Bhava happens. The form, the word will be remain as same as previous. But whenever it is Dirgha, then it will become Hrasva. So that is one rule. And here, Pachyate Odanaha. Pachyate, here the Ayadi Sandhi rule applies here. Once the Ayadi Sandhi takes place here, Pachyat, for Ekara, I will be Adesha. Then Pachyatayodanaha, that form we will get. But when Ayadi Sandhi takes place, then the ya will be deleted. Means that will become Lopa. So, a will be remaining a. That's why Pachyata Odanaha. Mahoday, how do we know that sometimes this can Raja Rishihi api vaktum shakyate va tatra एवमेव पच्यतायोदनः इति तत्रापि गुणसन्धेः अपि उक्तं खलु गुणसन्धिः अपि कदाचित् एतद् भवति पुनः सवर्णदीर्घस्य अपि यदा सवर्णदीर्घसन्धिः न भवति तदानीं कदाचित् प्रकृतिभावः एव भवति सुख आसने उपविशतु सवर्णदीर्घसन्धि सम्यक् भगिनि धन्यवादः सुजाता भगिनी राम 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 नमस्ते भगिनी नमस्ते विष्णवे नमः अस्तु एकं हिंट ददामि सन्धिः कः भवितुम् अर्हति अत्र अयादि सन्धि उत्तमम् भारतस्य राष्ट्रैक्यं जगति प्रसिद्धमस्ति राष्ट्रैक्यम् इत्यत्र सन्धिः कः प्रथमं विभागं करोतु ऐ इति आगतम् अस्ति राष्ट्रैक्यं सम्यक् पररूपसन्धिः वा एकं गुणसन्धि
गुणसन्धौ ओकारः आदेशः भवति, न तु ऐकारः। वृद्धिसन्धिः। अग्रे परोपकाराय इदं शरीरम्। पर उपकार पर उपकार प्लस परोपकाराय सवर्ण दीर्घ संधि सवर्ण दीर्घ संधौ, so similar letter should be there in paravarna. अयादि संधि सूर्य उदयः, which sandhi it is? गुण संधि सेम। पर उपकाराय गुणसन्धि। उत्तमम्। धन्यवादः। लास्ट वन, तस्मा इमां शाटिकां देहि। अस्तु, अत्र अहमेव वदामि। तस्मै इति भवति, तस्मै इमां शाटिकां देहि, प्रकृतिभाव, यु विल बी लोप इति। एवं धन्यवादः। धन्यवादः। फणिराज महोदय। आम् महोदय। कोऽपि को प्लस अपि, कोऽपि ओ प्लस कोऽपि कोऽपि अत्र इदं सिम्बॉल चिह्नं दृष्ट्वा कः सन्धिः इति अवगन्तव्यम्। सिंबल अवग्रह चिह्नम्। अवग्रह पूर्वरूप अवग्रह चिह्न, अवग्रह चिह्न, करेक्ट। अस्तु अस्तु महोदय, अस्तु, धन्यवादः। देवेन्द्रः अमरावत्यां वसति। देवेन्द्रः देवेन्द्रः, देव प्लस इन्द्रः, अ प्लस इ गुणसन्धिः भवति। उत्तमम्। बालकावागते माता गृहे आसीत्। बालका वागते, बालका वागते, बालक प्लस अवागते। आगते इति विभागः। आगते, बालकाव प्लस आगते, बालकावगते, बालकाव प्लस बालकौ आगते। द्विवचन बालकौ प्लस आगतौ, बालकौ आगतौ, बालकावगते, बालकावगते। औ प्लस बालकौ आगते, अयादि सन्धि। सम्यक्, अयादि सन्धि। अस्तु अस्तु अस्तु। रामेण सह लक्ष्मणोऽपि वनं गतवान्। लक्ष्मणोऽपि, लक्ष्मण प्लस अपि, लक्ष्मण प्लस अपि, लक्ष्मणोऽपि, लक्ष्मणो प्लस अपि। अस्तु। सन्धिः ओ प्लस पूर्वरूप संधि। सम्यक्, धन्यवाद। उत्तमं, धन्यवादः महोदय। श्रीलता भगिनी।
पिता भ्रात्राह्वानं कृतवान्. भ्रात्रा प्लस आह्वानं सवर्ण दीर्घ संधि. Oh, sorry ma'am. Yes, sir. बालिका पठन्त्यपि पाठं विस्मृतवान्. पठन्ति प्लस अपि e plus n संधि. This also पठन्त्यपि. नदीष्वपि मीनाः सन्ति. नदीषु प्लस अपि नदीष्वपि u plus this is also n संधि. सदैव महौत्सुक्यं मास्तु. सदा प्लस एव सदैव प्लस ए वृद्धि संधि. महौत्सुक्यं महौत्सुक्यं महा प्लस औत्सुक्यं प्लस that is also वृद्धि संधि में. मास्तु मा प्लस अस्तु सवर्ण दीर्घ संधि. मास्तु. सम्यक्, उत्तमं भगिनी. धन्यवादः. समयः अस्ति वा? अस्तु, अन्तिमम् एकः अभ्यासः अस्ति. इदम् अहमेव सूचयामि. एवं किं मैच द फॉलोइंग इति अस्ति. राम उपविशति. राम उपविशति. अत्र अकारः अस्ति, उकारः परवर्णे अस्ति, अतः ओकारः आदेशः भवति. सो इट इज गुणसन्धि. रामोपविशति. हरे ए अयादि संधि. एंड सूर्यचंद्रौ एतौ. सूर्यचंद्रावेतौ सेम अयादि संधि. पितृ अंकनी. पित्रंकनी यन संधि. एंड नेक्स्ट राज प्लस ऋषिः. सो हियर two sandhi can happen here. One, when sandhi happens, then it is guna sandhi, rajarshihi. Otherwise rajarishihi, then prakriti bhava. So gauri shaha, gauri ishaha savarna dirgha sandhi. Nari rinam, same here also. The same rule will apply here, applies here. So here I will take prakriti bhava. And bhanu eva, bhanveva, so yan sandhi. Vadhu urmika, vadhurmika savarna dirgha sandhi. Next mala iti, maleti guna sandhi. au a idam udaharanartham darshitamasti atra. अयादि संधि. ग्राम ऋषभः, ग्रामर्षभः वृद्धि संधि. ग्राम ऋषभः इत्यत्र किं संधि द्वयं भवति. अत्र प्रकृति भावः इति स्वीकृतः. यत्र एकं, यत्रैकं वृद्धि संधिः. इति उपायः, इत्युपायः यण् संधिः. राजा ऐश्वर्यं, राजैश्वर्यं वृद्धि संधिः. वृक्षे अस्ति, वृक्षेस्ति पूर्वरूप संधिः. प्रकृति भावः इति पूर्वरूप संधिः अपि भवितुम् अर्हति. नरा उदारौ, अत्र प्रकृति भावः वलोपः, वकारलोपः. हरौ आगतौ, हरावागतौ अयादि संधि. सो अद्य किं किं पठितवन्तः. एकं सुभाषितानि, पदसंग्रहः इत्यस्य परिचयं प्राप्तवन्तः. एवं अभ्यासस्य प्रश्नाः, प्रश्नानाम् उत्तराणि चर्चितानि. अत्र लिंक्स् सन्ति, एकवारम् अवलोकयन्तु. यदि न ज्ञायते अग्रिमपर्याये अष्टाध्यायी इत्यस्य कथम् उपयोगः करणीयः इति गतपर्याये स्क्रीन् शेर् न जातम् इति उक्तवन्तः. तद् अवश्यम् अग्रिमपर्याये कुर्मः. So those who have not received book yet, please mail to Samskrita Bharati. This is Samskrita Bharati mail ID. Please mail and mention where means center, which center you have been taken in for previous pravesha
exam, please mention the Pravesha center when you mail them. According to that, you will get the books. If your center is in Karnataka, means Bangalore, then you will receive book from Bangalore itself. If the center is different, then they will provide the local address or phone number. Please, those who have not received book yet, please mail to this ID. Prashnaha santi va? So in the how to identify Purvapada, so in the Lakshmanopi, Ramena saha Lakshmanopi vanam gatavan. It is there in the question. So Lakshmanopi, if you have observed the Lakshmanopi, there some avagraha chinnam was there. When it avagraha chinna is there, then we know the Purva Varna should be Okara or Ekara. Then Lakshmano api. Lakshmanaha iti adau bhavitum arhati. Anantaram Lakshmano iti bhavati. Ubhayam api shakyate bhagini. Vishnu Priya bhagini. We can split the word like Lakshmanaha api also and Lakshmanopi. In the basic level, we have taught Lakshmano api. So the same questions what we have discussed in today's class, the same questions are uploaded in previous class curriculum, means in there it is available as exercise 2 questions. You can find there. In the Visheshana, Dasha means the Sankhya Vachaka. Dasha Mandirani, Dasha Pustakani, Dasha Balakaha, like that. It is Visheshana. Sankhya Vachaka is also becomes Visheshana. Prayaha Prashnaha na santi iti manne. Astu. Atreva samapayamaha. Agre पुनः शुक्रवासरे कक्षा भविष्यति. धन्यवादः. राम राम राम.